नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवा यावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापि शलेः औतोंशसोः एङिपररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। लघुसिद्धान्तकौमुद्याः चतुर्थे अस्मिन् अध्याये अस्माभिः गुणसन्धिः वृद्धिसन्धिश्च अधीयते। तत्र यण् यान्तवान्तादेशः इति सन्धिद्वयं यत्र एकस्यैव वर्णस्य स्थाने आदेशः भवति। अचिपरे इकः यण् अचिपरे एचः अयवायावः इति। किन्तु ततः परम् एकः पूर्वपरयोः इत्यस्मिन् अधिकारे इतः परं ये ये सन्धयः सन्ति स्वरसन्धिषु गुणसन्धिः वृद्धिसन्धिः पूर्वरूपं पररूपं सवर्णदीर्घसन्धिः सर्वत्रापि पूर्वपरयोः एकः आदेशः भवति। पूर्वम् इति पञ्चमी विभक्त्या निर्दिश्यते, परं सप्तमी विभक्त्या उभयोः स्थाने एकादेशः भवति। अतः एते सन्धयः एकादेशसन्धयः इति उच्यन्ते। तत्र प्रथमः गुणसन्धिः। गुणः इति संज्ञा, अदेङ्गुणः इति संज्ञासूत्रं भवति। अ एङ् एतेषां वर्णानां गुणः इति संज्ञा भवति। तत्र मध्ये तकारः अस्ति, तपरः तत्कालस्य इत्यनेन तत्कालसवर्णानां ग्रहणं भवति। अतः अत् इत्युक्ते अ इति ह्रस्वः, ह्रस्वस्य अकारस्य ग्रहणं भवति। त् एङ् इत्यत्र एङ् ए ओ इति दीर्घौ, अतः दीर्घयोः एकार ओकारयोः ग्रहणं भवति। अ ए ओ एतेषां त्रयाणां वर्णानां गुणः इति संज्ञा भवति व्याकरणे। ततश्च आद्गुणः इति सन्धिसूत्रं येन गुणसन्धिः विधीयते। गुणसन्धिविधायकं सूत्रं किम् इति प्रश्नः क्रियते चेत् आद्गुणः इत्येव उत्तरम्। तत्र अवर्णात् आत् इति अ इत्यस्य पञ्चमी विभक्तिः, अवर्णात् अचिपरे पूर्वपरयोः एकः गुणः आदेशः भवति इति सूत्रार्थः। अ ह्रस्वः वा दीर्घः वा आकारः, अग्रे अच् ह्रस्वो वा दीर्घो वा अज्वर्णः अस्ति चेत् तत्र उभयोः स्थाने अ ए ओ एतेषु त्रिषु अन्यतमः वर्णः आदेशः भवति इति सूत्रार्थः। तत्र इकारः अस्ति चेत् एकारः आदेशः, उकारः अस्ति चेत् ओकारः, यत्र ऋकारः लकारो वा अस्ति तत्र उरण्रपरः इति परिभाषासूत्रमस्ति। उः स्थाने ऋकारस्य लकारस्य स्थाने यः अण् आदेशः सः रपरः भवति इति सूत्रार्थः। तत्र र इति प्रत्याहारः निर्दिश्यते। हयवरट् इत्यत्र रेफः, लण् इत्यत्र अकारः, र इति प्रत्याहारः। तत्र अकारस्य लण् सूत्रस्थ अवर्णस्य
उपदेशे अजनुनासिक इत् इत्यनेन इत् संज्ञा अस्ति। अतः आदिरन्तेन सहेता इत्यनेन र प्रत्याहारः भवति। र प्रत्याहारेण वर्णद्वयं गृह्यते, रेफः लकारः। अतः यत्र ऋकारस्य स्थाने आदेशः भवति तत्र अर् इर् उर् इति रेफ परः सः वर्णः आदेशः भवति। यत्र लकारस्य स्थाने अण् आदेशः भवति सः लपरः। अल् इल् उल् इत्येवं भवति इति उरण्रपरः इति परिभाषासूत्रेण ज्ञायते। अतः आद्गुणः इति सूत्रेण यत्र वयं गुणादेशं कुर्मः, अकारः ऋकारः अस्ति चेत् पूर्वपरयोः स्थाने अर् इति आदेशः भवति। सः वस्तुतः गुणः, अकारः गुणः रपरः भवति। एवमेव अकार लकारयोः स्थाने यत्र गुणादेशः क्रियते तत्र अल् इति आदेशः भवति। अकारः गुणः लपरः भवति, तत्र लकारः तस्मात् परतः भवति इत्येवं ए ओ अर् अल् इति आदेशाः भवन्ति। एकारः ओकारः अकारश्च गुणसंज्ञकः वर्णः, अत एव अयं सन्धिः गुणसन्धिः इत्युच्यते। अकारात् इ उ ऋ ल एतेषु परेषु एव गुणसन्धिः भवति। अकारात् अकारे परे सवर्णदीर्घः, अकारात् एज् वर्णे परे वृद्धिः इत्येवम् अपवादः उच्यते। तद्विषये वयम् अग्रे जानीमः। आद्गुणः इत्यस्य उदाहरणान्यपि अस्माभिः ज्ञातानि। उप इन्द्रः उपेन्द्रः, अकार इकारयोः एकारः। गंगा उदकं गंगोदकम्, आकार उकारयोः ओकारः। कृष्ण ऋद्धिः, अर् इति आदेशः। तव लकारः तवल्कारः, अल् इति आदेशः। इर् उर् इत्यादि कुत्र भवति इति प्रश्नः। गुणसन्धौ न भवति, अन्यानि सूत्राणि सन्ति यत्र इकारः आदेशः विधीयते। मया गतवर्गे उक्तं कृ धातुः अस्ति, तस्य इकारः आदेशः भवति ऋत इद्धातोः इति सूत्रेण। तत्र इर् इति भवति, कृ किरति इत्यादिषु इर् इति आदेशः। एवम् उर् इत्यादि अन्येषु स्थलेषु भवन्ति। सर्वमपि सन्धौ एव भवेदिति नियमः नास्ति। सन्धिः इति व्याकरणस्य बहु लघु अंशः एव। तत्र सुबन्तप्रक्रिया तिङन्तप्रक्रिया इत्यादि बहवः अंशाः सन्ति। तत्र रपरत्वं भवति। अर् इर् उर् इत्यादि सर्वेषाम् उदाहरणं तत्र लभ्यते। इदानीम् अद्यतनविषयं प्रविशामः। वृद्धिसन्धि विधायकं मुख्यं सूत्रम् अत्र अधीयते। वृद्धिसन्धौ वस्तुतः बहवः नियमाः सन्ति। तत्र सूत्राणि अपि सन्ति, वार्तिकानि अपि सन्ति। तत्र प्रधानं सूत्रम् एव अद्य अधीयते। तत्र सप्त अच्सन्धिभेदाः इति ज्ञातम्। यण् सन्धिः अधीतः, इको एणचि इति। अयादिसन्धिः अपि ज्ञातः, एचो अयवायावः वान्तो यि प्रत्यये इति सूत्रद्वयम्। अध्वपरिमाणे च इति वार्तिकम् अपि तत्र दृष्टम्। गुणसन्धिः आद्गुणः इति गुणसन्धिविधायकं सूत्रम्। अधुना वृद्धिसन्धिं प्रविशामः। तत्र पुनः यथा गुणसन्धौ गुणसंज्ञा अस्ति, गुणसन्धिः अस्ति, एवं वृद्धौ अपि वृद्धिः इत्युक्ते किम् इति आदौ ज्ञातव्यम्। वृद्धिरादैच् इति अष्टाध्याय्याः प्रथमं सूत्रम्। तत्र इदमपि वदन्ति, किम् अस्माकं शास्त्रेषु काव्येषु वा सामान्यतः आदौ मङ्गलश्लोकः इति भवति। मङ्गलं कृत्वा एव सर्वेषां ग्रन्थानाम् आरम्भः भवति।
किन्तु सूत्रकारः पाणिनिः तत्रापि अल्पाक्षरत्वम् एव इष्टवान्। यदि स्मरामः अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभमनमद्यं च सूत्रस्य लक्षणं भवति। तत्र वृद्धिः इति पदेन एव तेन मङ्गलं कृतम् इत्यपि वदन्ति। So वृद्धि is the first word of अष्टाध्यायी। सामान्यतः लोके वृद्धिः इत्यस्य अभिवृद्धिः ऐश्वर्यम् इत्येवं डेवलपमेंट इत्यर्थः अस्ति। अतः वृद्धिः इत्येव अष्टाध्याय्याः मङ्गलरूपेण वर्तते इति। वृद्धिरादैच् इति प्रथमं सूत्रं व्याकरणदृष्ट्या अत्र वृद्धिः इति संज्ञा विधीयते। वृद्धिः आदैच् इति आदैच् वृद्धिसंज्ञः स्यात् इति सूत्रार्थः। वस्तुतः आदैच् इति एकमेव पदम् अत्र यद्यपि आत् ऐच् इति दत्तम् आदैच् इति एकमेव पदं वृद्धिः इति प्रथमाविभक्तौ एकवचनान्तम् आदैच् इत्यपि प्रथमाविभक्तौ एकवचनान्तम्। प्रथमं सूत्रम् अनुवृत्तिः कापि नास्ति। संज्ञासूत्रं येन वृद्धिः इति संज्ञा विधीयते। यथा अ ए ओ एते त्रयः वर्णाः गुणसंज्ञकाः एवं आ ऐ औ इति त्रयाणां वर्णानां व्याकरणशास्त्रे वृद्धिः इति संज्ञा भवति। अतः वृद्धिः इत्युक्ते आकारः ऐकारः औकारो वा सर्वे दीर्घवर्णाः दीर्घाणां आकार ऐकार औकाराणां वृद्धिः इति संज्ञा भवति व्याकरणशास्त्रे। अत्रापि आत् ऐच् इत्यस्ति। यथा अदेङ्गुणः इत्यत्र दृष्टं नावगतम् अस्तु। यथा अदेङ्गुणः इत्यत्र तकारः तपरकरणं दृष्टम् अत्रापि तपरकरणम् अस्ति। अर्थात् तकारः अस्ति किन्तु तस्य अपेक्षा परतः एव अस्ति। अर्थात् तात् परः तपरः ऐच्। यथा तत्र तात् परः तपरः एङ् अत्र ऐच् ऐच् इत्युक्ते ऐ औ तपरौ ऐकार औकारौ अतः दीर्घयोरेव ऐकार औकारयोः वृद्धिसंज्ञा भवति। आकारः अस्ति किन्तु तत्र तपरकरणं न अपेक्ष्यते। It is not required to say that it is tapara. अदेङ्गुणः इत्यत्र ह्रस्वः अकारः अस्ति। यदि तपरः नास्ति तकारः नास्ति तर्हि तत्र सर्वेषामपि अकाराणां ग्रहणं भवति इति सम्भवः अस्ति। अत्र तु यदा आ इति स्पष्टं दीर्घस्य उच्चारणं क्रियते तत्र दीर्घः एव ह्रस्वः अपि न भवति प्लुतः अपि न भवति। अतः आकारस्य विषये अत्र तपरकरणस्य अपेक्षा नास्ति इत्येव। यदि क्रियते तर्हि समानमेव भवति दीर्घः आकारः इत्येव अपेक्षा नास्ति। ऐच् इत्यत्र तु यदि तकारः नास्ति तर्हि यदि तपरः अकारः ऐच् नास्ति तर्हि सर्वेषामपि ग्रहणं स्यात् इति संशयः भवति। अतः अत्र तात् परः तपरः तपरकरणम् इति स्वीक्रियते। Okay, so the ta is there. The actual application of taparas tatkalasya restriction of savarnas is required in case of aich, because in the absence of the aich can represent all their varieties, which is 12 each. But for akara, whether we have ta or not, it will still represent only dirgha, so it doesn't matter much. That is all is there. अत्र भ्रमस्य अपेक्षा नास्ति। अदेङ्गुणः इत्यत्र अकारार्थमपि तकारः अपेक्ष्यते एङर्थमपि अपेक्ष्यते। अत्र तु केवलम् ऐजर्थम् एव तपरकरणम् इति सिद्धान्तः। अत्र पूर्वतन स्लैड् मध्ये ऐच् इति अस्ति। अत्र वस्तुतः ऐच् एव
सो आत् ऐच् इति तत्र आकारः ऐकारः औकारः सर्वेपि दीर्घाः एव गृह्यन्ते। अस्तु, एवञ्च दीर्घः ऐकारः औकारः आकारः एतेषां वृद्धिः इति संज्ञा भवति। वृद्धिसन्धि विधायकं सूत्रं तु वृद्धिरेचि इति। अत्रापि यथा अदेङ्गुणः आद्गुणः अत्रापि वृद्धिरादैच् इति संज्ञासूत्रं वृद्धिरेचि इति विधिसूत्रमस्ति, सन्धि विधायकं सूत्रम्। आत् एचि परे आद्गुणः इत्यतः आत् इति अनुवर्तते। संहिताधिकारः अस्ति, एकः पूर्वपरयोः इत्यपि अधिकारः अस्ति। आत् एचि परे वृद्धिः एकादेशः स्यात् गुणापवादः इति ग्रन्थे एव स्पष्टमुच्यते। इदं विधिसूत्रं येन वृद्ध्यादेशः विधीयते। सूत्रस्य अर्थः अत्यन्तं सरलः। पूर्वतनसूत्रं ज्ञातं चेत् इदं निश्चयेन ज्ञायते। वृद्धिः एचि आत् इति आद्गुणः इत्यतः अनुवर्तते। संहितायाम् आत् एचि पूर्वपरयोः एका वृद्धिः। एकः इत्यस्ति, वृद्धिशब्दः स्त्रीलिङ्गे इत्यतः एका वृद्धिः इत्युच्यते। एकः वृद्ध्यादेशः इत्यपि वक्तुं शक्यते। देयर इज नथिंग वेरी स्पेशल अबाउट इट। संहितायां सत्याम् आत् इति पुनः अ इत्यस्य पंचमी विभक्तिः। अवर्णः तस्मात् एचि परे एच् इत्यस्य सप्तमी विभक्तिः एचि। सो व्हेन फॉलोड बाय ए ओ ऐ औ पूर्वपरयोः वृद्धिः एकादेशः भवति। अतः आत् एचि। सो अ अत्रापि ह्रस्वः दीर्घः सर्वं भवति। एच् इत्यत्र तु दीर्घः अस्त्येव। पूर्वपरयोः वृद्धिः। सो वृद्धिः इत्युक्ते आकारः ऐकारः औकारो वा आदेशः भवति। आत् परस्य आत् इत्युक्ते अवर्णात् सवर्णग्रहणं भवति। एचि परे प्रत्याहारः ए ओ ऐ औ पूर्वपरयोः वृद्धिः। वृद्धिः इत्युक्ते आकार ऐकार औकाराः। अवर्णाद् एज्वर्णे परे पूर्वपरयोः वृद्धिः एकादेशः भवति। अत्यन्तं सरलं वस्तुतः सूत्रम्। अत्र पूर्ववर्णः अकारः। सो सर्वत्र अकारः एव, ह्रस्वः वा दीर्घः वा, तस्य स्थानं कण्ठः। परतः एकारः ऐकारो वा अस्ति चेत् कण्ठः कण्ठतालु आन्तरतम्यात् ऐकारः आदेशः भवति। एवमेव अकारात् ओकारे औकारे वा परे औकारः आदेशः भवति। ऐ औ आकारः वृद्धिवर्णः चेदपि वृद्धिरेचि इति सूत्रे आकारः आदेशः न भवति। Even though akara is included in vruddhi letters, in vruddhirechi we do not see an example where akara is the adesha. ऐकारः औकारः द्वयमेव भवति। अन्यानि सूत्राणि सन्ति। वृद्धिरेचि इति एकमेव सूत्रं न, बहूनि सूत्राणि सन्ति यत्र वृद्धिः भवति। तत्र अन्येषु सूत्रेषु इदानीमेव पश्यामः अग्रे, अन्येषु सूत्रेषु आकारः आदेशः भवति। विशिष्य ऋकारस्य स्थाने आकारः भवति। तत्रापि उरण्ड्रपरः इत्यनेन आर् इति आदेशः भवति। तत् अन्यत्र पश्यामः। अत्र तु वृद्धिरेचि इत्यत्र ऐ अथवा औ एतयोरेव आदेशत्वं भवति। उदाहरणानि अत्यन्तं प्रसिद्धान्येव। कृष्ण एकत्वम्। अकारात् आत् एचि परे वृद्धिः। अकार एकारयोः स्थाने वृद्धिः ऐकारः।
कृष्णैकत्वम् कृष्ण एकत्वम् कृष्णैकत्वम् अकार एकारयोः स्थाने ऐकारादेशः भवति उदाहरणानि ज्ञायन्त एव कृष्णस्य एकत्वम् एकरूपता सर्वेषु एकः एव अस्ति इत्यर्थे कृष्णैकत्वम् गंगा ओघः गंगौघः गंगा नदी तस्याः ओघः ओघः इत्युक्ते वेगः जलस्य वेगः the force of the flow of the river is called ओघ प्रवाहः जलसमूहः इत्यादि अर्थाः सन्ति गंगौघः आकाराद् ओकारे परे औकारः आदेशः देव ऐश्वर्यं देवैश्वर्यं देवानाम् ऐश्वर्यं the wealth of gods so अकार ऐकारयोः ऐकारः कृष्ण औत्कण्ठ्यं कृष्णस्य कृष्णे वा औत्कण्ठ्यम् उत्कण्ठा उत्कण्ठा इत्युक्ते कस्यचित् विषये अत्यन्तं तीव्रा इच्छा अथवा औत्सुक्यं so extreme interest or passion or longing for something is called outkantya उत्कण्ठायाः भावः औत्कण्ठ्यम् so कृष्ण औत्कण्ठ्यं कृष्णौत्कण्ठ्यम् अत्र एकारः अस्ति चेदपि ऐकारः अस्ति चेदपि ऐकारः एव आदेशः अतः पूर्वं किम् अस्ति इति अर्थम् अनुसृत्य किञ्चित् अथवा प्रक्रियां ज्ञात्वा एव वक्तुं शक्यते so is it krishna aikatvam or krishna ekatvam so krishnaikatvam ityasti krishnaikyam ityasti chet krishna ekatvam krishnaikatvam कृष्ण ऐक्यं कृष्णैक्यं तत्र पदं किम् अस्ति इति अर्थान् अनुसृत्य अस्माभिः वक्तव्यं भवति right so it is the same in all sandhis यद्यपि सन्धौ अर्थस्य अपेक्षा नास्ति तथापि पदं किम् अस्ति इति ज्ञात्वा एव सन्धेः विच्छेदः अस्माभिः वक्तुं शक्यते अत्र सन्धौ एवमेव तत्र सन्धियोजनम् एवं सन्धिविभजनम् इत्येव प्रश्नाः सन्ति अद्य समयः अस्ति अतः अग्रिमखण्डमपि पश्यामः ततः पूर्वं प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति एकः प्रश्नः अस्ति is there a place where vriddhi is not used but guna is used a plus a here vriddhi has to happen but guna happens see if in place of vriddhi guna would happen then guna would be an apavada to vriddhi but it is the reverse vriddhihi gunasya apavadaha iti yada uchyate agrima varge the next part that is immediately after this idanim वृद्धि सन्धेः अपरमेकं सूत्रं पश्यामः अग्रिमवर्गे वयम् उत्सर्ग अपवाद विषये पश्यामः तदा ज्ञायते कः उत्सर्गः कः अपवादः गुणः उत्सर्गः वृद्धिः अपवादः तपरकरणे तकारः एव किमर्थम् अन्यः कोऽपि वर्णः भवितुमर्हति वा इति प्रश्नः यः कोऽपि वर्णः स्वीक्रियते चेत् सः प्रश्नः भवत्येव any letter you take you can ask that question he has to take some letter सामान्यतः उच्चारणार्थं तपरकरणार्थमपि पाणिनिना तकारः एव प्रयुक्तः अस्ति स एव किमर्थं स्वीकर्तव्यः इत्यस्य प्रायः उत्तरं न स्यात् मया तु न ज्ञायते अन्तिमसूत्रे अपि मङ्गलवचनस्य विषये इति
तत्र वृद्धिरादैच् इति अष्टाध्याय्याः प्रथमं सूत्रम् अ अ इति अन्तिमं सूत्रम् उभयत्रापि अ अकारः विष्णुः इत्यर्थः अपि अस्ति अतः एवं आदौ अन्ते च पाणिनिना अल्पाक्षरत्वेनैव मङ्गलं कृतम् इति उच्यते तत्र अ इति विषये अन्याः अपि कथाः सन्ति तत्र काचित् कथा अस्ति पाणिनिः व्याघ्रेण मारितः इति तस्य अन्तिमं वचनं यदा व्याघ्रः तस्य उपरि आक्रमणं कृतवान् तदा अ इति यदुच्यते तदेव तस्य अन्तिमं वचनम् इत्यपि वदन्ति एतत्तु अस्ति किन्तु प्रथमपदस्य अन्तिमपदस्य च मङ्गलार्थकत्वम् अस्ति सूत्रेषु एकवारं केनचिदत्र पृष्टम् अत्र कुत्र दोषः आसीदिति वृद्धिरादैच् इति सूत्रे अत्र पदच्छेदे आत् एच् इति आसीत् तत्र ऐच् इति भवेत् इति टङ्कणदोषः आसीत्. So if you have taken a printout or downloaded it already, please make a change.